ॐ हरिः ॐ महावंशी विभूषितकरा नवनीतदाभा पीताम्बरा अरुणबिम्बफलादरोष्टा पूर्णेन्दुसुन्दरमुखा अरविन्दनेत्रा कृष्णात् परं किमपि तत्त्वमहं न जाने। कस्तूरीतिलकं ललाटपटले वक्षस्थले कौस्तुभं नासाग्रे वरमौक्तिकं करतले वेणुकरे कङ्कणं सर्वाङ्गे हरिचन्दनं सुललितं कण्ठे च मुक्तावली गोपस्त्री परिवेष्टितो विजयते गोपालचूडामणि बर्हापीडं नटवरवपुः कर्णयो कर्णिकारं बिभ्रदवासः कनककपिशं वैजयन्तीं च मालां करन्ध्रान् वेणो अधरसुदया पूरयन् गोपविन्दे बृन्दारण्यं स्वपदरमणं प्राविशदगीतकीर्तिः। ॐ नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाशिशिरोरुवाहवे सहस्रनाम्ने पुरुषाय सात्वते सहस्रकोटियुगधारणे नमः। पुण्य पवित्र बद्रिकाश्रम तीर्थ में ब्रह्म कपाल, ब्रह्म तीर्थ, मोक्ष तीर्थ कहते काशी मरणान मुक्ति, बदरी गमनान मुक्ति। काशी में शरीर छोड़ने से मोक्ष मिलता है, लेकिन बद्रिकाश्रम में आने मात्र से जीव को भगवान के शाश्वत वैकुंठ की प्राप्ति हो जाती है। ऐसा ये दिव्य तीर्थ है। घर मंदिर के द्वारा इस दिव्य तीर्थ में महातिल तर्पण महापिंडदान का कार्यक्रम यजमान परिवारों के समस्त पूर्वजों को दिव्यता की, मोक्ष की, सदगति की प्राप्ति के लिए प्रारंभ करें। उससे पूर्व माँ भगवती अलकनंदा के पावन पुनीत तट पर बैठ करके अलकनंदा के चरणों में वंदन करेंगे, प्रार्थना करेंगे। हमारे यजमान परिवारों के समस्त पूर्वजों को मोक्ष की प्राप्ति हो, सदगति की प्राप्ति हो। ओम नमामि गंगे स्तव पाद पंकजम सुरासुरे वंदित दिव्य रूपम भुक्तिं च मुक्तिं च ददासि नित्यं भावानुसारेण सदा नराणाम्। ॐ भगवति तव तीरे नीरमात्रा सरोऽहं विगत विषय तृष्णं कृष्णमाराधयामि। सकलकलुषभङ्गे स्वर्गसोपानसङ्गे तरलतरतरङ्गे देवी गङ्गे प्रसीद। मकरवाहिन्ये नमः, विष्णुपदे अलकनन्दाय नमः, गङ्गादेव्ये नमो नमः। पूजनार्थे ध्यानार्थे अनन्तकोटि नमस्कारान् समर्पयामि। ॐ गङ्गे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु। पुष्कराध्यानि तीर्थानि गङ्गाद्यसरितस्तथा आयान्तो मम यजमानस्य दुरितस्य सर्वोपचारार्थे गन्धाक्षत जवाक्षतान् समर्पयामि। ॐ अपवित्रा पवित्रो वा सर्वावस्थां गतोऽपि वा यः स्मरेत् पुण्डरीकाक्षं सभायाभ्यन्तरच्युति पुण्डरीकाक्षाय नमः। पुनातो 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 अच्युताय स्वाहा, केशवाय स्वाहा, माधवाय स्वाहा, नेत्राचम्यः अच्युताय स्वाहा, केशवाय स्वाहा, माधवाय स्वाहा, गोविन्दाय नमः। हस्तौ प्रक्षाल्यः। ॐ अपसर्पन्तु ते भूता ये भूता भुवि हे भूता विघ्नकर्तारः ते नश्यन्तु शिवाज्ञया। अपाक्रामन्तु भूतानि पिशाच सर्वतो दिशो सर्वेषामवरोधेन पिण्डादि तर्पणादि कर्म समारभे। ॐ प्राच्ये दिशे नमः, ॐ भवाच्ये दिशे नमः, ॐ प्रतीच्ये दिशे नमः, ॐ उदीच्ये दिशे नमः, ॐ ऊर्ध्वाय नमः, अंतरिक्षाय नमः, शेषकर्म भूम्ये नमो नमः, पूजा भूम्ये नमः, ब्रह्म कपाल मोक्ष तीर्थेभ्यो नमः। अस्यासन मंत्रस्य मेरुपिष्टा ऋषि शुक्लं छन्दा पूर्वो देवता आसन पवित्रीकरणे विनियोगः। धरण्ये नमः, भूमिवास्तोपदेवताय नमः। सर्वोपचारार्थे गन्धाक्षतपत्रपुष्पाणिं समर्पयामि। अलङ्कारार्थे अक्षेषु पूजयामि। पुष्पाणिं पुष्पमालां समर्पयामि। ॐ पृथिवी त्वया धृता लोका देवी त्वं विष्णुना धृता त्वं च धारय मां भद्रे पवित्रं कुरु चासनं। पद्मासनाय नमः, कमलासनाय नमः, विमलासनाय नमः, गुरुवासनाय नमः, पित्रासनाय नमः। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरा गुरुर्साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। धरण्ये नमः, भूमिवास्तोपदेवताय नमः। पूजनार्थे ध्यानार्थे अनंत कोटि नमस्कारान् समर्पयामि। गरुड़ मार्कंडेय नारद वराह नरसिंह पंचशिलायोर्मध्ये शुद्धो भद्रकाश्रम मोक्ष भूमे नमः। ओम मंगम मरे पुलकभूषणमाश्रयन्ते भृंगांगने मुकुलाभरणं तमालम् अंगे किता विभूतिर्पाङ्गलीला मांगल्यदास्तमम मंगल देवताया धरण्ये नमः। भोजनार्थे गयाये नमः। श्राद्धारंभे गयां ध्यात्वा ध्यात्वा देवं गदाधरं स्वपितरेन्मन यजमानस्य पितरेन्मनसा ध्यात्वा तदा श्राद्धं समाचरेत्। ओम हरि ओम मा धरण्ये नमः। गरुड़ मार्कंडेय नारद वराह नरसिंह पंचशिलायोर्मध्ये शुद्धो बदरीवन भूम्ये नमः। पूजनार्थे ध्यानार्थे अनंत कोटि नमस्कारान् समर्पयामि। ओम हरि ओम महा स्वस्ति शान्तिः। ओम तीक्ष्ण महाकाय कल्पांत दहनोपमा भैरवाय नमस्तुभ्यं मनुज्ञादात्मरजे क्षम क्षेत्रपालाय नमः। ओम बम बटक भैरवाय नमः। घंटाकर्णाय नमः। पूजनार्थे ध्यानार्थे अनंत कोटि नमस्कारान् समर्पयामि। हस्त प्रक्षालनम। ओम स्वस्ति शान्तिः। श्रीमन्नारायणाय नमः। बदरीश्वराय नमः। लक्ष्मीनारायणाय नमः। ओम हरि ओम मा गौरी गणेशाभ्यां नमः। ओम स्वस्ति न इंद्रो बृहस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ओम द्योः शांति अंतरिक्षं शांति पृथिवी शांति आपः शांति ओषधयः शांति वनस्पतयः शांतिर्विश्वे देवाः सुशांतिर्भवतु। श्रीम ओम हरि ओम मा गणानां त्वा गणपतिगं हवामहे प्रियाणां त्वा प्रियपतिगं हवामहे निधीनां त्वा निधिपतिगं हवामहे। वशौ मम आहमजानि गर्भधमात्मजासि गर्भधम्म अम्बे अम्बिके अम्बालिके न मानयति कश्चनां सदत्तत्ततः सुभद्रिकां कां पीलवासिनीं मा सुशान्तिर्भवतु। श्रीमन्महागणाधिपतये नमः। लक्ष्मीनारायणाभ्यां नमः। उमामहेश्वराभ्यां नमः। वाणी हिरण्यगर्भाभ्यां नमः। सची पुरंदराभ्यां नमः। या माता पितृचरणकमलेभ्यो नमः। इष्ट देवताभ्यो नमः। कुलदेवताभ्यो नमः। ग्राम देवताभ्यो नमः। स्थान प्रधान देवता श्रीमन्नारायणाय नमः। बदरीश्वराय नमः। ब्रह्मकपाल तीर्थेभ्यो नमः। अलकनंदाय नमः। उर्वशी पीठाय नमः। भैरवी चक्राय नमः। अनंताय नमः। कूर्माय नमः। शेषाय नमः। गरुड़ मार्कंडेय वराह नरसिंह पंचशिलायोर्मध्ये शुद्धो बदरिकाश्रम मोक्ष भूमे नमः। मोक्ष भूमे नमः। रिद्धि सिद्धि सहिताय नन्नारायणाय नमः। ओम रिद्धि सिद्धि सहिताय श्रीमन महागणाधिपतये नमः। ओम श्रीमन महागणाधिपतये नमः। ओम सुमुखाय नमः। सुमुखस्य एकदन्तश्च कपिलो गजकर्णक लंबोदरश्च विकटो विघ्ननाशो विनायक धूम्रकेतुर्गणाध्यक्षो भालचन्द्रो गजानन द्वादशैतानि नामानि या पठेच्छिडयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटे चैव विघ्नस्तस्य न जायते। शुक्लां वरदनं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अभिवसिद्धार्थसिद्ध्यर्थं पूजितो यातुराधुरे सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोस्तुते। ॐ वक्रतुण्ड महाकाय कोटिसूर्य समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। ॐ गौरी गणेशाभ्यां नमः। पूजनार्थे ध्यानार्थे अनंत कोटि नमस्कारान् समर्पयामि। ॐ स्वस्ति शान्तिः। ॐ हरिः ॐ मा नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गित्सेभ्यो गित्सपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो। ॐ अम्बे अम्बिके अम्बालिके नमानयति कश्चनां सशस्तत्वकः सुभद्रिकां काम्पीटवासिनीं मा। ॐ गौरी गणेशाभ्यां नमः। पाद्यं अर्घ्यम् आचमनीयं जलं समर्पयामि। पाद्यादनिं सम्पूज्य सर्वोपचारार्थे गन्धाक्षरपत्रपुष्पाणिं समर्पयामि। अलङ्कारार्थे अक्षेषु पूजयामि। पुष्पाणिं पुष्पमालां समर्पयामि। ॐ हरिः ॐ मा नमस्करोमि विघ्नेश्वराय वरदाय सुरप्रियाय लम्बोदराय सकलाय जगद्दिताय नागाननाय सुतयज्ञविभूषिताय गौरीसुताय गणनाथ नमो नमस्ते। त्वं वैष्णवी शक्ति अनन्तवीर्या। विश्वच्च बीजं परिमासि माया सम्मोहितं देवी समस्तमेतात् त्वं मयि प्रसन्ना भविमुक्ति हेतु रिद्धि सिद्धि प्रदे देवी स्वर्गमुक्ति प्रदायिनी सर्वस्यार्ति हरे देवी नारायणी नमोस्तुते। रोगान् शेषान् पञ्चितुष्टा हरुष्टा तु कामान् सकलान् अभिष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितायां श्रितां प्रियान्ते रिद्धि सिद्धि प्रदे देवी स्वर्गमुक्ति प्रदायिनी सर्वस्यार्ति हरे देवी नारायणी नमोस्तुते। गौरी गणेशाभ्यां नमः। पूजनार्थे ध्यानार्थे अनंत कोटि नमस्कारान् समर्पयामि। ओम गौरी आदि सहित षोडश मातृकाय नमः। श्री आदि सहित सप्तघृत मातृकाय नमः। ओंकार श्री स्वस्तिकाय नमः। पूजनार्थे ध्यानार्थे अलंकारार्थे अर्चे शिव पूजयामि। गौरी आदि सहित षोडश मातृकाय नमः। श्री आदि सहित सप्तघृत मातृकाय नमः। ओंकार श्री स्वस्तिकाय नमः। पाद्यादनिं संपूज्य सर्वोपचारार्थे गन्धाक्षरपत्रपुष्पाणिं समर्पयामि। अलंकारार्थे अर्चे शिव पूजयामि। पुष्पाणिं पुष्पमालां समर्पयामि। नमस्करोमि। ओम ब्रह्माणि कमलेन्दु सौम्य बदना माहेश्वरी लीलया कौमारी रिपुदर्पनाथन करी चक्रायुधा वैष्णवी वाराही गर्भोर गुरु गुरुमुखी चैन्द्री च वज्रायुधा चामुण्डा गणनाथ रुद्र सहिता रक्षन्तु मां मातरः। गौरी पद्मासजी मेधा सावित्री विजया जया देवसेना स्वधा स्वाहा मातरो लोकमातरा दिट्टिवृष्टि तथा तुष्टि आत्मना कुलदेवता गणेशेनादिकायिता वृद्धो पूजा च षोडश गौरी आदि सहित षोडश मातृकाय नमः। श्री आदि सहित सप्तगण मातृकाय नमः। ओंकार श्री स्वस्तिकाय नमः। पूजनार्थे ध्यानार्थे अनंत कोटि नमस्कारान् समर्पयामि। अनया पूजया श्री गौर्यादि सहित षोडश मातृकाय श्री आदि सहित सप्तकृत मातृका देवताभ्यो प्रियन्तां नमः। जपा कुसुम शङ्कासं नवग्रह मंडलेभ्यो नमः। अधिदेवताभ्यो नमः। प्रत्यधिदेवताभ्यो नमः। पंचलोकपाल दश दिक्पालेभ्यो नमः। ओम हरि ओम महा जपा कुसुम शङ्कासं काश्यपेमाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरा। सूर्याय नमः। आवाहयामि स्थापयामि पूजयामि। धरणी गर्भसम्भूतं विद्युत्तेजसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं मङ्गलाय नमः। आवाहयामि स्थापयामि पूजयामि। प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं। बुधाय नमः। आवाहयामि स्थापयामि पूजयामि। देवानां च मुनीनां च गुरुं काञ्चन सन्निभं बुद्धिभूतं तु लोकेशं तं गुरुं बृहस्पतये नमः। आवाहयामि बुधाय नमः। बृहस्पतये नमः। आवाहयामि स्थापयामि पूजयामि। हेमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्र प्रवक्तारं भार्गवं शुक्राय नमः। आवाहयामि स्थापयामि पूजयामि। नीलाञ्जन समाभासं रविपुत्रं नमाग्रजं छायामार्तण्ड सम्भूतं नमामि शनैश्चराय नमः। आवाहयामि स्थापयामि पूजयामि। अर्धकाय महावीर्यं चन्द्रादित्य विमर्दनं सिंहगागर्भसम्भूतं तं राहुपुरं राहवे नमः। आवाहयामि स्थापयामि पूजयामि। पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मं घोरं तं केतु प्रणमाम्यहं। केतवे नमः। आवाहयामि स्थापयामि पूजयामि। अधिदेवताभ्यो नमः। प्रत्यधिदेवताभ्यो नमः। पंचलोकपाल दश दिक्पालेभ्यो नमः। आवाहयामि स्थापयामि पूजयामि। ॐ हरि ओम श्रीमन्नारायणाय नमः। पाद्याद्रिं सम्पूज्य ॐ हरि ओम पाद्यं अर्घ्यं आचमनीयं जलं समर्पयामि। पाद्याद्रिं सम्पूज्य सर्वोपचारार्थे गन्धाक्षरपत्रपुष्पाणिं समर्पयामि। ॐ त्वां गन्धर्वाघनस्त्वाम् इन्द्रस्त्वां बृहस्पति त्वां मोपति सोमो राजा विद्वान् यक्षमादमुच्यता। सर्वोपचारार्थे गन्धाक्षरपत्रपुष्पाणिं समर्पयामि। ॐ हरिः ॐ। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्दिशीमतः सुरुचो वेनावः सुबुदिनापमाचपिताः सतस्य योनिम सतस्य विवः ब्रह्मणे नमः। ब्रह्मकपालतीर्थेभ्यो नमः। ॐ इदं विष्णुर्विचक्रमे त्रिधानिदधे पदम्मा समूढमत्यभागं सुरेज्वाः विष्णवे नमः। ॐ नमस्ते रुद्रमन्यवतो तैघवे नमः। बाहुभ्यां मुतरे नमः। रुद्राय नमः। ॐ त्रातारमिन्द्रमवितारमिन्द्रगुं हवे हवे शोम धातमादिन्द्रः। ॐ इन्द्राय नमः। ब्रह्मणे नमः। विष्णवे नमः। रुद्राय नमः। इन्द्राय नमः। पाद्यं अर्घ्यम् आत्मनीयं जलं समर्पयामि। त्रिपादूर्ध्वोदयत्पुरगः पादोच्चेहा भत्पुनः ततो विक्वं चक्रामच्चाधनासनेभिः। ॐ गन्धद्वारां दुरादृशां। नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहो बहु ऐश्वर्यं गन्धाक्षरपत्रपुष्पाणिं समर्पयामि। अलङ्कारार्थे अक्षेषु पूजयामि। पुष्पाणिं पुष्पमालां समर्पयामि। पत्रपुष्पाणिं समर्पयामि। ॐ हरिः ॐ मायं ब्रह्मा वरुण नमस्करोमि। यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तनवन्ति दिव्ये तवे वेदेशाङ्गपदक्रमोपनिषदे गायन्ति यं शामगा ध्यानावस्थित तद्गतेन मनसा पश्यन्ति यं योगिनो यस्यां तं न विदुत्सुरासुरगणा देवाय तस्मै नमः। ॐ ब्रह्मणे नमः। पूजनार्थे अनन्तकोटि नमस्कारान् समर्पयामि। ॐ कस्तूरी तिलकं ललाटपटले वक्षस्थले कौस्तभं नासाग्रे वरमौक्तिकं करतले वेणुगरे कङ्कणं सर्वाङ्गे हरिचन्दनं सुललितं कण्ठे च मुक्तावली गोवस्त्रे परिवेष्टितो विजयते गोपालचूडामणि। ॐ विष्णवे नमः। ॐ हरिः ॐ कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। रुद्राय नमः, इन्द्राय नमः, शतक्रतवे नमः। पूजनार्थे ध्यानार्थे अनन्तकोटि नमस्कारान् समर्पयामि। अनया पूजया श्री देवताभ्यो प्रीयेताहं नमः। ॐ स्वस्तिः शान्तिः। ॐ स्वस्तिः शान्तिः। सर्वारिष्टसुखान्तिर्भवतु। ॐ नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाशिशिरूर्वाहवे सहस्रनाम्ने पुरुषाय सात्वते सहस्रकोटि उदाहरणे नमः। नमस्ते कमलनाभाय नमस्ते जलसायिनि नमस्ते केशवानन्दं वासुदेव नमोऽस्तुते। ॐ महाविष्णवे नमः। शालिग्रामाय नमः। पुरुषसूक्तेन अभिषेकः। ॐ हरिः ॐ मा सहस्रशीर्घा पुरुषः सहस्राक्षो सहस्रपात् शभूमिघ्नं सर्वतस्कृत्वा ततिष्ठदशाङ्गुलं पुरुषै वेदग्मुं सर्वं जडभूतं यच्च भाव्यं उदामृतत्वशेषानो ददन्नेनातिरोति नेतामानस्य महिमातो जायाच्च पूरुकः पादोच्चविषमा भूतानि त्रिपादस्यां तन्वे त्रिपादोर्धौ दयत्पुरुषः पादोत्सेहा भवत्पुनः ततो विक्वं रत्नामच्चाशनानशनेभिः ॐ ततो विराडज्जायत विराजो अधिपूर्वः स जातु हत्यरिच्यत पश्चात् भूमिमतो पुरः तस्माद्यज्ञात् सर्वौतः संवृतं प्रगदाजम्म पशौता चक्रे वायव्यानारण्य ग्राम्याच्यते तस्माद्यज्ञात् सर्वौतरिचः सामानि जग्निरे छन्दागुंसि जग्निरे तस्माद्यजुस्तस्माद्दजायत तस्मादशवाजायन्तजे केचो भयाततः गावो जग्निरे तस्मात् तस्माज्जाता जावयः तं यज्ञं परैः प्रोक्षन् पुरुषं तेन देवाय जन्तसाध्यारिखयुज्यते यत्पुरुषं यददुः कथितात्मकल्पयन् मुखं किमस्यासीत् किं बाहु किमोरूपादा उच्येते ब्राह्मणोच्चमुखमासीत् बाहुराजन्यः कृतः ऊरु तदस्य तद्वयस्यः पदभ्याङ्गो शूद्रो अजायत चन्द्रवामनशो जातचक्षोः सूर्यो अजायत श्रोत्राद्वायुच्च प्राणश्च मुखादग्निरजायत नौं नाभ्यासीदन्तरिक्षगुं श्रीष्णोद्योः शमवर्धत पदभ्यां भूमिर्दिशः श्रोत्रान् तथा लोकान् न कल्पयन् यत्पुरुषेण विका देवाजग्नमतन्वत वदन्तो चासीदाज्यं ग्रीष्मैद्वा शरद्धरेः सप्तास्यासन् परिदयस्त्रिः सप्तसमितः कृताः देवाजद्दग्नन्तन्वानाबद्धन् पुरुषं पदं वा जग्नेन जग्निवै जन्त देवास्तानि धर्माणि प्रमान्यासन्नाति अनागं महिमान सजन्त यत्र पूर्वे साध्याः सन्ति देवाः। ॐ मद्भ्यः संवृतः पृथिव्यैरसाद्य विश्वकर्मणः समवर्तताग्रे तस्य तुष्टा विदधद्रूपमे तन्मृतस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तमादित्यवरुणं तमसः परस्तात् तमेव तिथित्वातिमृत्युमेति नान्यः पन्था विदधे अनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरा तस्मिन्नस्तत्रुभुवनानि विश्वा यो देवेभ्यातपति यो देवानां पुरोहितः पूर्वोज्यो देवेभ्यो जातो नमो रुचाय ब्राह्मणे रुचं ब्राह्मण जनयन्तो देवाग्रे तद्ब्रुवन्ना यस्तेवं ब्राह्मणो विजया तस्य देवासन्नते श्रीश्च लक्ष्मीश्च पतन्यां बहुरात्रे पार्श्वे नक्षत्राणि रूपमश्विनो व्यातं ईष्णन्निघाणं मुम्बयघाणं सर्वलोकं मयिषाणः। ॐ हरिः ॐ मा नमोऽस्तुनन्ताय सहस्रमूर्तये सहस्रपादाशिशिरूर्वाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारणे नमः। नमस्ते कमलनाभाय नमस्ते जलसायिनि नमस्ते केशवानन्दं वासुदेव नमोऽस्तुते। बर्हापीठं नटवरवपुः कर्णयो कर्णिकारं बिभ्रतवासः कनकविशं धैर्यन्तीं च मालां रन्ध्रान् वेणुवदरसुदया पूरयन् गोपविन्दे बृन्दारण्यं समदरमणं प्राविशदगीतकीर्ति सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे। तापत्रय विनाशाय श्री कृष्णाय वयं नमः। ओम श्रीमन्नारायणाय नमः। वासुदेवाय नमः। सिद्धिप्रदं पुण्यकृते सुजालं वक्षस्थलालम्ब विशालमालं शालं कृतं चन्दनचारुभालं वंदे मुदा श्री बद्री विशालं बदरीश्वराय नमः। लक्ष्मीनारायणाय नमः। श्रीमन्नारायणाय नमः। वासुदेवाय नमः। श्रीकृष्णचंद्र परमात्मने नमः। ओम हरिः ओम महा स्वस्ति शांति। श्रीमन्नारायणाय नमः। वासुदेवाय नमः। श्रीकृष्णचंद्र परमात्मने नमः। स्वस्ति शांति। ओम जग्नेन जग्नमय जंत देवा सानि धर्माणि प्रथमान्या सन्ना देहनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः। ॐ राजाधिराजाय प्रसय्यसायिने नमो ब्रह्मश्रवणाय कुर्महे शमे कामान् कामकामाय मह्यं कामेश्वरो श्रवणो दधातु कुबेराय वैश्रवणाय महाराजाय नमः। ॐ स्वस्ति साम्राज्यं भोज्यं स्वराज्यं वैराज्यं पारमेष्टं राज्यं महाराज्यमाधिपत्यमयं समुद्रपर्यन्ताय सात् सार्वभौम सार्वाय शान्तादा प्रार्थात् पृथिव्यै समुद्रपर्यन्ताय एकराडिते तदप्येष श्लोको गीतो मरुतः परिवेष्टारो मरुतस्याभिसङ्गृहे आभिक्षितस्य काम्रप्रेण विश्वे देवाः सभासद इति शान्तिः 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 इति पुरुषसूक्तेन अभिषेकः। श्रीमन्नारायणाय नमः। लक्ष्मी सहिताय गरुडारूढाय नारायणाय नमः। यजमानस्य सर्वपितृ उद्धारय मोक्षय शान्ति शान्ति शान्तिः। ॐ हरिः ओं महा। सर्वेषां यजमानानां प्रथमः पितृकर्मनिमित्तः तर्पणं तिलाञ्जलिं कुर्यातः। ॐ आवाह्येतः देवताभ्यो पितृवैश्यो महायोगिभ्येव च नमः स्वाहा। सुदाये नित्यमेव नमो नमः। देवताभ्यो पितृवैश्यो महायोगिभ्येव च नमः स्वाहा। सुदाये नित्यमेव नमो नमः। आगच्छन्तु मम यजमानस्य सर्वेषां कारुण्यपितॄणां पितुः पितामह परपितामहानां मातुः पितामहीं परपितामहीनां वसुरुद्रादित्यस्वरूपाणां सर्वेषां कारुण्यपितॄणाम् आगच्छन्तु आगच्छन्तु इमं गृह्णान्तुं जलाञ्जलिं महा हस्ते तिलाक्षितेन मादायः। ॐ हरि ओं विष्णुर्विष्णुर्विष्णुः विष्णुः हरिर्हरि श्रीमद्भगवतो महापुरुषस्य विष्णुराज्ञा पर्वतमानस्याद्य ब्रह्मणोनि द्वितीयप्रहरार्धे श्रीश्वेतवराहकल्पे वैवस्वतमन्वन्तरे अष्टाविंशत्तमे कलियुगे कलिप्रथमचरणे जम्बुद्वीपे भरतखण्डे भारतवर्षे आर्यावर्ते एकदेशान्तर्गत हिमवत्पर्वत एकदेशे केदारखण्डे षष्ठी संवत्सराणां मध्ये व्यवहारिक वर्तमान उत्तरे कालनाम दक्षिणे क्रोधी नाम संवत्सरे मासानां मासोत्तमे मासे शौरमानेन कन्यार्घः आश्विनमासे शुभे कृष्णपक्षे महालयपक्षान्तर्गतः अद्य दिवसः उत्तरे कालनाम दक्षिणे क्रोधे नाम संवत्सरे मासानां मासोत्तमे मासे आश्विनमासे कन्यार्घः चान्द्रमानेन भाद्रपदमासे शुभे महालयपक्षान्तर्गतः कृष्णपक्षे कृष्णपक्षस्य उदयकालिन्यायां नवम्यायां तदुपरि दशम्यायां स्वपुण्यतिथो अद्य दिवसः सर्वेषां यजमानानां कारुण्यपितॄणाम् उद्धारणार्थं मोक्षार्थम् अमुकमुक गोत्रोद्भवस्य अमुकमुकनाम्नाहं पितॄणां मोक्षार्थं तर्पयामि तर्पयामि वर्मा गोत्रम् अनुपरमानाम्ना यजमानस्य सर्वकारुण्यपितॄणां मोहन तारिणी वर्मा कालिका प्रसाद सहितः सुधा नमस्तर्पयामि तर्पयामि तर्पयामि कश्यप गोत्रं भारती भाञ्जी सहितः यजमानस्य सर्वकारुण्यपितॄणां सदा नमस्तर्पयामि तर्पयामि तर्पयामि राजोरा गोत्रं पूरञ्चन्द्रनाम्ना यजमानस्य सर्वकारुण्यपितॄणां माहिलाल सहितः सदा नमस्तर्पयामि तर्पयामि तर्पयामि अत्रिगोत्रोद्भवस्य पुरुषोत्तम देशपाण्डे नाम्ना यजमानस्य सर्वकारुण्यपितॄणां काशीनाथ सहितः सदा नमस्तर्पयामि तर्पयामि तर्पयामि वीरगोत्रोद्भवस्य अमित प्रमोद नीलगिरि नाम्ना यजमानस्य सर्वकारुण्यपितॄणां प्रमोद गोपीनाथ नीलगिरि सहितः स्वदा नमस्तर्पयामि स्वदा नमस्तर्पयामि स्वदा नमस्तर्पयामि। तदनन्तरं कौशिक गोत्रं डॉक्टर सुभाष चंद्रदास नाम्ना यजमानस्य सर्वेषां कारुण्यपितॄणां राजकिशोर देवासर्वणं सहितः स्वदा नमस्तर्पयामि तर्पयामि तर्पयामि। पराशर गोत्रं राखी कुमारी नाम्ना यजमानस्य सर्वकारुण्यपितॄणां दिलीप कुमार नाम्ना सहितः। स्वदा नमस्तर्पयामि तर्पयामि तर्पयामि। चतुर्थ गोत्रम हरीश जोशी नाम्ना यजमानस्य सर्वकारुण्यपितॄणां शकुन्तला जोशी सहितः तृप्यतामिदं सतिलं जलं स्वदा नमस्तर्पयामि तर्पयामि तर्पयामि। आत्रेयस गोत्रम शरद कुमार पंद्रवाड़ नाम्ना यजमानस्य शेषावतार नाम्ना यजमानस्य अप्पाराव नाम्ना यजमानस्य आत्रेयस गोत्रोद्भवस्य तत्सर्वेषां कारुण्यपितॄणां तृप्यतामिदं सतिलं जलं गङ्गाजलं वा स्वदा नमस्तर्पयामि स्वदा नमस्तर्पयामि स्वदा नमस्तर्पयामि। तदनन्तरं शिवगोत्रं नवीन बी बोरे गोड़ा मंजुला कृपालता नाम्ना यजमानस्य सर्वकारुण्यपितॄणां सत्रा केम्पे सहितः सत्रा केम्पे सहितः थोपम्मा सिन्धे गोड़ा लक्कम्मा सहितः तृप्यतामिदं सतिलं जलं गङ्गाजलं वा स्वदा नमस्तर्पयामि स्वदा नमस्तर्पयामि स्वदा नमस्तर्पयामि। तदनन्तरम् ॐ हरिः ओं महा विष्णुर्विष्णुर्विष्णुः सर्वेषां यजमानानां कारुण्यपितॄणाम् अतः पिण्डप्रदानेन सर्वेषां यजमानानां प्रथमः वर्मा गोत्रोद्भवस्य अनुपर्मनाम्ना यजमान सर्वकारुण्यपितॄणां मोहन तारिणी वर्मा कालिका प्रसाद सहितः वैकुण्ठलोक प्राप्तो नारायण प्रसादे एष पिण्डं ते उपतिष्ठतां। महाकाश्यप गोत्रोद्भवस्य भारती भाञ्जी नाम्ना यजमानस्य सर्वकारुण्यपितॄणां वैकुण्ठलोक प्राप्तो नारायण प्रसादे एष पिण्डं ते उपतिष्ठतां। राजोरा गोत्रं पूरनचन्द्र नाम्ना यजमानस्य सर्वकारुण्यपितॄणां माहिलाल सहितः वैकुण्ठलोकप्राप्तये नारायण प्रसाद एष पिण्डं ते उत्तिष्ठतां। महाअत्रिगोत्रोद्भवस्य पुरुषोत्तम देशपाण्डे नाम्ना यजमानस्य सर्वकारुण्यपितॄणां वैकुण्ठलोकप्राप्तये नारायण प्रसादे एष पिण्डं ते उपतिष्ठतां। महा काशीनाथ सहितः सर्वकारुण्यपितॄणां वैकुण्ठलोकप्राप्तये एष पिण्डं ते उपतिष्ठतां। महा वीरगोत्रोद्भवस्य अमित प्रमोद नीलगिरि यजमानस्य सर्वकारुण्य तदनन्तरं वीरगोत्रोद्भवस्य अमित प्रमोद नीलगिरि नाम्ना यजमानस्य सर्वकारुण्यपितॄणां प्रमोद गोपीनाथ नीलगिरि सहितः वैकुण्ठलोकप्राप्तये नारायण प्रसाद स्वरूपे एष पिण्डं ते उपतिष्ठतां। महाकौशिक गोत्रोद्भवस्याः तदनन्तरं कौशिक गोत्रोद्भवस्याः डॉक्टर सुभाष चंद्र दास नाम्ना यजमानस्य सर्वकारुण्यपितॄणां राजकुमार देवासनवासे वैकुण्ठलोकप्राप्तये नारायण प्रसादे एष पिण्डं ते उपतिष्ठतां। महा उपतिष्ठतां। महा तदनन्तरं पराशर गोत्रोद्भवस्य राखी कुमारी नाम्ना यजमानस्य सर्वकारुण्यपितॄणां दिलीप कुमार सहितः वैकुण्ठलोकप्राप्तये नारायण प्रसादे एष पिण्डं ते उपतिष्ठतां। महा तदनन्तरं चतुर्थ गोत्रम हरीश जोशी नाम्ना यजमानस्य सर्वकारुण्यपितॄणां शकुन्तला जोशी सहितः वैकुण्ठलोकप्राप्तये नारायण प्रसादे एष पिण्डं ते उपतिष्ठतां। महा आत्रेयस गोत्रं शरद कुमार पंद्रवाड़ा शेषावतार अप्पाराव नाम्ना यजमानस्य सर्वकारुण्यपितॄणां शेष प्रसाद शिवराव सहितः वैकुण्ठलोकप्राप्तये नारायण प्रसादे एष पिण्डं ते उपतिष्ठतां। महा तदनन्तरं नवीन बी बोरे गौड़ा मंजुला कृपालता शिवगोत्रोद्भवस्य सर्वकारुण्यपितॄणां सत्रा किम्पे थोपम्मा सिन्धे गौड़ा लक्कम्म सहितः वैकुण्ठलोकप्राप्तये नारायण प्रसादे अमृतस्वरूपे एष पिण्डं ते उपतिष्ठतां। महा तदनन्तरम् अतः पूजनं सर्वेषां यजमानानां पितॄणां सर्वेषां यजमानानां पितॄणां पूजयित्वा ॐ त्वां गन्धर्वा आखन स्वामिन्द्र स्वां बृहस्पति त्वां मोगदे सोमो राजा विद्वान् यक्ष्मादमुच्चरः गन्धाक्षितेन सम्भोज्यः। ॐ चन्दनं पान्तुः गन्धं पान्तुः गन्धाक्षितपत्रपुष्पाणिं समर्पयामि। तदनन्तरं तुलसी हेमरूपां च रक्तरूपां च मञ्जरे अलङ्काररूपेण पत्रपुष्पाणिं समर्पयामि। सर्वेषां पितॄणां स्वस्थानः वैकुण्ठवासः, सर्वेषां पितॄणां स्वस्थान वैकुण्ठवासः। तुलसी हेमरूपां च रत्नरूपां च मञ्जरी अलङ्काररूपेण पत्रपुष्पाणिं समर्पयामि। अतः सभी यजमान परिवारों से निवेदन कि अपने जितने भी कोई रह गया हो, कोई छूट गया हो, तो उन सबसे क्षमा प्रार्थना करें। ओम हरि ओम महा अयोध्या मथुरा माया काशी कांची अवंतिका पुरी द्वारवती शैव सप्तेता मोक्षदायकः। ॐ हरिः ओं महा सप्तेता मोक्षदायकः। सर्वेषां कारुण्यपितॄणां ब्रह्मकपालशिलोपरिः स्वस्थान वैकुण्ठवासः। अंत में अगर कोई रह गया तो उसके लिए। उन सभी ज्ञात अज्ञात पितरों के लिए ओम नरकेषु समस्तेषु यातनासु च स्थिता तेषां माप्येयनाय दीयते सलिलं भया ये बान्धवश्च ये जनमानि बान्धवा ते तृप्तिमखिला यान्तु यस्माञ्छतो विवाञ्छतिः सर्वेषां कारुण्यपितॄणां स्वधा नमस्तर्पयामि स्वधा नमस्तर्पयामि स्वधा नमस्तर्पयामि। समस्त यजमान परिवारों की मुक्ति के लिए यहाँ पर आज दसवीं और एकादशी, नवमी और दसवीं का ये श्राद्ध किया गया है। नवमी दोपहर तक, नवमी 12:30 बजे और उसके पर्यंत दशमी, उस तिथि में इन पूर्वजों की तृप्ति के लिए यहाँ पर ये श्राद्ध कर्म पिंडदान किया गया है। अब इन सभी पिंडों को माँ अलकनंदा में विसर्जन किया जाएगा और हम नारायण से प्रार्थना करेंगे कि यजमान परिवार के समस्त पूर्वजों को मुक्ति मिले, मोक्ष मिले, वैकुंठ मिले। बोल बद्री विशाल की जय।